अथ ऋग्वेदे गणपतिसूक्तम्। श्रीगुरुभ्यो नमः। हरिः ॐ। आतो न इन्द्रक्षुमन्तं चित्रं ग्राभं शङ्गृभाय महाहस्ते दक्षिणेन विद्माहित्वा तु विकूर्मिन् तु विदेष्णन् तु विमघम् तु विमात्रमवोभिः न हित्वा शूरदेव नमर्तासोदित्सन्तं भीमन्नगां वारयन्ते एतोन्विन्द्रं स्तभामेषा नम्बस्मस्वराजं न राधसामर्धिषन्नः प्रस्तोषदुपगासि सच्छ्रवत् सामगीयमानम् अभिराधसा जुगुरत् आनो भरदक्षिणेन विसव्येन प्रमृश इन्द्रमानो वसोर्निर्भाक उपक्रमस्वा भरधृषत धृष्णो जनानाम् अदाशोष्टरस्य वेदाः इन्द्रय उनुते अस्ति वाजो विप्रेभिः सनित्वः अस्माभिः सुतं सनुहि सद्यो जुवस्ते वाजा अस्मभ्यं विस्पश्चन्द्राः वसैश्च मक्षुजरन्ते गणानान्त्वा गणपतिं हवामहे कविं कवीनामुपमश्रवस्तमम् ज्येष्ठराजं ब्रह्मणां ब्रह्मणस्पत आनशृण्वन् नोतिभिः सेदसादनम् निशुषेदगणपते गणेशु त्वामाहुर्विप्रतमं कवीनां न ऋते त्वत्क्रियते किञ्चनारे महामर्कं मघवन् चित्रमर्च अभिख्यानो मघवन्ना धमानान् सखे बोधिवसुपते सखीनां रणं कृधिरणकृत्सत्यसुष्मा भक्ते चिदाभजा राजे अस्मान् ॐ शान्तिः शान्तिः शान्तिः। हरिः ॐ।